ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि दिव्यो यो नः प्रचोदयात्। ఎక్స్ట్రా ఉన్నవాళ్ళు పక్కన నిలబడండి, వెనక ఉన్న వాళ్ళకి ఇక్కడ చెప్పే విషయాలు వాళ్ళకి అర్థం కావాలి. దయచేసి ఆవులు వేసేటప్పుడు ఎవరు నిలబడద్దు, నిలబడి ఉన్నవాళ్ళు కూర్చోండి, పక్కగా జరగండి. నిలబడిన వాళ్ళందరూ కూర్చోండి. गायत्री माता की, वेद भगवान की, वेद भगवान की। అక్షరాలు పూలు ఉన్న అబ్బాయికి రమ్మ, కిందకి రమ్మ. तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री तन्नाम अनिष्ट निवारणार्थम् अभीष्ट सिद्ध्यर्थम् आहुतिः। ॐ पंचवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय इदं नमः। ॐ पंचवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय इदं नमः। ॐ पंचवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय इदं नमः। पर्यावरण संशोधनार्थम् आहुतिः। పృథ్వీ నుండి నక్షత్ర మండలం వరకు వ్యాపించి ఉన్న స్థూల మంత్రం చెప్పినప్పుడు 4 చోట్ల పెట్టుకోవాలి.